श्रीभूतनाथगीतासु तृतीयोऽध्यायः। श्रीभगवानुवाच त्रिगुणेभ्यो बभूवश्च पञ्चभूतानि पार्थिव सत्त्वात् शब्दयुतं चासीत् अनन्तं मेदिनीपते। शब्दस्पर्शयुतो वायुराकाशात् समजायत शब्दस्पर्शस्वरूपेस्तु वह्निरासीत् सदा गतेः। शब्दस्पर्शञ्च रूपेण रसेन च युतं जलं धनञ्जयात् समुत्पन्नं भूयः शृणु महामते। शब्दस्पर्शस्वरूपेण गन्धेन च रसेन च जलाच्च सम्बभूवाथ धरणीपते। एवञ्च पञ्चभूतेभ्यो प्रपञ्चोऽयमजायत त्रिगुणाः सन्ति भूतेषु तेषु सर्वेषु सर्वदा। आधिक्यात् तत्त्वभेदेन तत्प्रकारं निशामय। सदा सत्त्वगुणाधिक्यं पुष्करे वर्तते नघ रजस्तमश्च राजर्षे किञ्चित् किञ्चित् च विद्धि भो। समे सत्त्वं रजो वायु वर्तते राजपुङ्गव वर्ततेऽथ तमः किञ्चित् भूयः शृणु महामते। वह्नौ तु तामसाधिक्यं तदर्धस्तु रजो गुणः सत्त्वं तु वर्तते किञ्चित् यथाकाशे तथा जले। त्रिगुणाः सन्ति वै राजन् समत्वेन च ते भुवः। एवं पञ्चसु भूतेषु त्रिगुणाः सन्ति सर्वदा। कृत्वा तु पञ्चीकरणं पुनस्तान् भूतपञ्चकान् तस्मात् सृजति वै देहं जन्तोश्च जगदीश्वरः। तस्मिन् विशति जीवोऽपि पूर्वकर्मानुसारतः। सत्त्वांशान् निर्जराः सर्वे बभूवुर्धरणीपते। सत्त्वराजससंयुक्ता गन्धर्वाः किन्नरास्तथा गुह्यकाश्च नृपश्रेष्ठा पिशाचः सत्त्वतामसात्। दिव्याश्च सृष्टयो ह्येवं संक्षेपात् कथिता मया। भूमौ चतुर्विधा प्रोक्ताः सृष्टयश्च महामते। योनिजा चाण्डजा पश्चात् क्लिन्नजा स्वेदजा विभो। मानुषाश्च मृगाद्याश्च योनिजाः परिकीर्तिताः। पन्नगाश्च विहङ्गाश्च सर्वे च जलजन्तवः। अण्डजाश्चेति कथ्यन्ते तेषु पल्लीमृगादयः। जलूकाश्चलभाश्चाथ विविधाः कृमिजातयः। क्लिन्नजा इति कथ्यन्ते राजशेखरभूपते। मत्कुणाश्चाथ यूकाश्च लतावृक्षादयो नृप। स्वेदजा इति कथ्यन्ते किञ्चित् भेदं वदाम्यहं। लतावृक्षादयः केचित् वदन्ति क्लिन्नजा इति। क्षित्याः स्वेदोद्भवात्ते च स्वेदजाः कथ्यते मया। मद्वाक्यवच्च विद्वांसो वदन्ति नृपसत्तम। धरण्यां सर्वजन्मेभ्यो अत्युत्कृष्टं जन्म मानुषं तच्छक्यं वेदितुं ब्रह्मन् मानुषैश्चाप्यतो नृप। मानुषादन्यजन्तुस्तेत् वेदितुं भुवि न क्षमः। इति श्रीब्रह्माण्डपुराणे भूतनाथोपाख्याने श्रीभूतनाथगीतासु गुणत्रययोगो नाम तृतीयोऽध्यायः। अथ